प्रणम्यं शिरसा देवं गौरीपुत्रं विनायकम् भक्तावासं स्मरे नित्यम् आयुत्कामर्थसिद्धये। प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकम् तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकम् लम्बोदरं पञ्चमं च षष्ठं विकटमेव च सप्तमं विघ्नराजेन्द्रं धूम्रवर्णं तथास्तनम् नवमं बालचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तु गजाननम् द्वादशतानि नामानि त्रिशिन्धं यं पतेन्नरः न च विघ्नं भयं तस्य सर्वसिद्धिकरं परम् विद्यार्थी लभते विद्यां धनार्थी लभते धनिं पुत्रार्थी लभते पुत्रं मोक्षार्थी लभते गतिम् जपेत् गणपतिस्तोत्रं सद्भैर्मासं फलं लदेत् संवत्सरेण सिद्धिं च लभते नत्र संशयः अष्टभ्यो ब्राह्मणेभ्यश्च लिखित्वा या समर्पयेत् तस्य विद्या भवेत् सर्वगणेशस्य प्रसादतः। ॐ प्रणम्यं शिरसा देवं गौरीपुत्रं विनायकम् भक्तावासं स्मरे नित्यम् आयुत्कामर्थसिद्धये। प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकम् तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकम् लम्बोदरं पञ्चमं च षष्ठं विकटमेव च सप्तमं विघ्नराजेन्द्रं धूम्रवर्णं तथास्तनम् नवमं बालचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तु गजाननम् द्वादशतानि नामानि त्रिशिन्धं यं पतेन्नरः न च विघ्नं भयं तस्य सर्वसिद्धिकरं परम् विद्यार्थी लभते विद्यां धनार्थी लभते धनिं पुत्रार्थी लभते पुत्रं मोक्षार्थी लभते गतिम् जपेत् गणपतिस्तोत्रं सद्भैर्मासं फलं लदेत् संवत्सरेण सिद्धिं च लभते नत्र संशयः अष्टभ्यो ब्राह्मणेभ्यश्च लिखित्वा या समर्पयेत् तस्य विद्या भवेत् सर्वगणेशस्य प्रसादतः। ॐ प्रणम्यं शिरसा देवं गौरीपुत्रं विनायकम् भक्तावासं स्मरे नित्यम् आयुत्कामर्थसिद्धये। प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकम् तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकम् लम्बोदरं पञ्चमं च षष्ठं विकटमेव च सप्तमं विघ्नराजेन्द्रं धूम्रवर्णं तथास्तनम् नवमं बालचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तु गजाननम् द्वादशतानि नामानि त्रिशिन्धं यं पतेन्नरः न च विघ्नं भयं तस्य सर्वसिद्धिकरं परम् विद्यार्थी लभते विद्यां धनार्थी लभते धनिं पुत्रार्थी लभते पुत्रं मोक्षार्थी लभते गतिम् जपेत् गणपतिस्तोत्रं सद्भैर्मासं फलं लदेत् संवत्सरेण सिद्धिं च लभते नत्र संशयः अष्टभ्यो ब्राह्मणेभ्यश्च लिखित्वा या समर्पयेत् तस्य विद्या भवेत् सर्वगणेशस्य प्रसादतः। ॐ प्रणम्यं शिरसा देवं गौरीपुत्रं विनायकम्
भक्तावासं स्मरे नित्यम् आयुत्कामर्थसिद्धये। प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकम् तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकम् लम्बोदरं पञ्चमं च षष्ठं विकटमेव च सप्तमं विघ्नराजेन्द्रं धूम्रवर्णं तथास्तनम् नवमं बालचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तु गजाननम् द्वादशतानि नामानि त्रिशिन्धं यं पतेन्नरः न च विघ्नं भयं तस्य सर्वसिद्धिकरं परम् विद्यार्थी लभते विद्यं धनार्थी लभते धनिम् पुत्रार्थी लभते पुत्रं मोक्षार्थी लभते गतिम् जपेत् गणपतिस्तोत्रं सद्भैर्मासेन फलं लभेत् संवत्सरेण सिद्धिं च लभते नत्र संशयः अष्टभ्यो ब्राह्मणेभ्यश्च लिखित्वा या समर्पयेत् तस्य विद्या भवेत् सर्वगणेशस्य प्रसादतः। प्रणम्यं शिरसा देवं गौरीपुत्रं विनायकम् भक्तावासं स्मरे नित्यम् आयुत्कामर्थसिद्धये। प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकम् तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकम् लम्बोदरं पञ्चमं च षष्ठं विकटमेव च सप्तमं विघ्नराजेन्द्रं धूम्रवर्णं तथास्तनम् नवमं बालचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तु गजाननम् द्वादशतानि नामानि त्रिशिन्धं यं पतेन्नरः न च विघ्नं भयं तस्य सर्वसिद्धिकरं परम् विद्यार्थी लभते विद्यं धनार्थी लभते धनिम् पुत्रार्थी लभते पुत्रं मोक्षार्थी लभते गतिम् जपेत् गणपतिस्तोत्रं सद्भैर्मासेन फलं लभेत् संवत्सरेण सिद्धिं च लभते नत्र संशयः अष्टभ्यो ब्राह्मणेभ्यश्च लिखित्वा या समर्पयेत् तस्य विद्या भवेत् सर्वगणेशस्य प्रसादतः। प्रणम्यं शिरसा देवं गौरीपुत्रं विनायकम् भक्तावासं स्मरे नित्यम् आयुत्कामर्थसिद्धये। प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकम् तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकम् लम्बोदरं पञ्चमं च षष्ठं विकटमेव च सप्तमं विघ्नराजेन्द्रं धूम्रवर्णं तथास्तनम् नवमं बालचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तु गजाननम् द्वादशतानि नामानि त्रिशिन्धं यं पतेन्नरः न च विघ्नं भयं तस्य सर्वसिद्धिकरं परम् विद्यार्थी लभते विद्यं धनार्थी लभते धनिम् पुत्रार्थी लभते पुत्रं मोक्षार्थी लभते गतिम् जपेत् गणपतिस्तोत्रं सद्भैर्मासेन फलं लभेत् संवत्सरेण सिद्धिं च लभते नत्र संशयः अष्टभ्यो ब्राह्मणेभ्यश्च लिखित्वा या समर्पयेत् तस्य विद्या भवेत् सर्वगणेशस्य प्रसादतः। प्रणम्यं शिरसा देवं गौरीपुत्रं विनायकम् भक्तावासं स्मरे नित्यम् आयुत्कामर्थसिद्धये।
प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकम् तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकम् लम्बोदरं पञ्चमं च षष्ठं विकटमेव च सप्तमं विघ्नराजेन्द्रं धूम्रवर्णं तथास्तनम् नवमं बालचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तु गजाननम् द्वादशतानि नामानि त्रिशिन्धं यं पतेन्नरः न च विघ्नं भयं तस्य सर्वसिद्धिकरं परम् विद्यार्थी लभते विद्यं धनार्थी लभते धनिं पुत्रार्थी लभते पुत्रं मोक्षार्थी लभते गतिम् जपेत् गणपतिस्तोत्रं सद्भैर्मासेन फलं लदेत् संवत्सरेण सिद्धिं च लभते नत्र संशयः अष्टभ्यो ब्राह्मणेभ्यश्च लिखित्वा या समर्पयेत् तस्य विद्या भवेत् सर्वगणेशस्य प्रसादतः। प्रणम्यं शिरसा देवं गौरीपुत्रं विनायकम् भक्तावासं स्मरे नित्यम् आयुत्कामर्थसिद्धये प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकम् तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकम् लम्बोदरं पञ्चमं च षष्ठं विकटमेव च सप्तमं विघ्नराजेन्द्रं धूम्रवर्णं तथास्तनम् नवमं बालचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तु गजाननम् द्वादशतानि नामानि त्रिशिन्धं यं पतेन्नरः न च विघ्नं भयं तस्य सर्वसिद्धिकरं परम् विद्यार्थी लभते विद्यं धनार्थी लभते धनिं पुत्रार्थी लभते पुत्रं मोक्षार्थी लभते गतिम् जपेत् गणपतिस्तोत्रं सद्भैर्मासेन फलं लदेत् संवत्सरेण सिद्धिं च लभते नत्र संशयः अष्टभ्यो ब्राह्मणेभ्यश्च लिखित्वा या समर्पयेत् तस्य विद्या भवेत् सर्वगणेशस्य प्रसादतः। प्रणम्यं शिरसा देवं गौरीपुत्रं विनायकम् भक्तावासं स्मरे नित्यम् आयुत्कामर्थसिद्धये प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकम् तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकम् लम्बोदरं पञ्चमं च षष्ठं विकटमेव च सप्तमं विघ्नराजेन्द्रं धूम्रवर्णं तथास्तनम् नवमं बालचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तु गजाननम् द्वादशतानि नामानि त्रिशिन्धं यं पतेन्नरः न च विघ्नं भयं तस्य सर्वसिद्धिकरं परम् विद्यार्थी लभते विद्यं धनार्थी लभते धनिं पुत्रार्थी लभते पुत्रं मोक्षार्थी लभते गतिम् जपेत् गणपतिस्तोत्रं सद्भैर्मासेन फलं लदेत् संवत्सरेण सिद्धिं च लभते नत्र संशयः अष्टभ्यो ब्राह्मणेभ्यश्च लिखित्वा या समर्पयेत् तस्य विद्या भवेत् सर्वगणेशस्य प्रसादतः। प्रणम्यं शिरसा देवं गौरीपुत्रं विनायकम् भक्तावासं स्मरे नित्यम् आयुत्कामर्थसिद्धये प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकम्
तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठं विकटमेव च सप्तमं विघ्नराजेन्द्रं धूम्रवर्णं तथास्तनं नवमं बालचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तु गजाननं द्वादशतानि नामानि त्रिशिन्धं यं पतेन्नरः न च विघ्नं भयं तस्य सर्वसिद्धिकरं परम् विद्यार्थी लभते विद्यं धनार्थी लभते धनिं पुत्रार्थी लभते पुत्रं मोक्षार्थी लभते गतिम् जपेत् गणपतिस्तोत्रं सद्भैर्मासेन फलं लभेत् संवत्सरेण सिद्धिं च लभते नत्र संशयः अष्टभ्यो ब्राह्मणेभ्यश्च लिखित्वा या समर्पयेत् तस्य विद्या भवेत् सर्वगणेशस्य प्रसादतः। ॐ प्रणम्यं शिरसा देवं गौरीपुत्रं विनायकम् भक्तावासं स्मरे नित्यम् आयुत्कामर्थसिद्धये प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठं विकटमेव च सप्तमं विघ्नराजेन्द्रं धूम्रवर्णं तथास्तनं नवमं बालचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तु गजाननं द्वादशतानि नामानि त्रिशिन्धं यं पतेन्नरः न च विघ्नं भयं तस्य सर्वसिद्धिकरं परम् विद्यार्थी लभते विद्यं धनार्थी लभते धनिं पुत्रार्थी लभते पुत्रं मोक्षार्थी लभते गतिम् जपेत् गणपतिस्तोत्रं सद्भैर्मासेन फलं लभेत् संवत्सरेण सिद्धिं च लभते नत्र संशयः अष्टभ्यो ब्राह्मणेभ्यश्च लिखित्वा या समर्पयेत् तस्य विद्या भवेत् सर्वगणेशस्य प्रसादतः। ॐ प्रणम्यं शिरसा देवं गौरीपुत्रं विनायकम् भक्तावासं स्मरे नित्यम् आयुत्कामर्थसिद्धये प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठं विकटमेव च सप्तमं विघ्नराजेन्द्रं धूम्रवर्णं तथास्तनं नवमं बालचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तु गजाननं द्वादशतानि नामानि त्रिशिन्धं यं पतेन्नरः न च विघ्नं भयं तस्य सर्वसिद्धिकरं परम् विद्यार्थी लभते विद्यं धनार्थी लभते धनिं पुत्रार्थी लभते पुत्रं मोक्षार्थी लभते गतिम् जपेत् गणपतिस्तोत्रं सद्भैर्मासेन फलं लभेत् संवत्सरेण सिद्धिं च लभते नत्र संशयः अष्टभ्यो ब्राह्मणेभ्यश्च लिखित्वा या समर्पयेत् तस्य विद्या भवेत् सर्वगणेशस्य प्रसादतः। ॐ प्रणम्यं शिरसा देवं गौरीपुत्रं विनायकम् भक्तावासं स्मरे नित्यम् आयुत्कामर्थसिद्धये प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं
लम्बोदरं पञ्चमं च षष्ठं विकटमेव च सप्तमं विघ्नराजेन्द्रं धूम्रवर्णं तथास्तनम् नवमं बालचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तु गजाननम् द्वादशतानि नामानि त्रिशिन्धं यं पतेन्नरः न च विघ्नं भयं तस्य सर्वसिद्धिकरं परम् विद्यार्थी लभते विद्यां धनार्थी लभते धनिम् पुत्रार्थी लभते पुत्रं मोक्षार्थी लभते गतिम् जपेत् गणपतिस्तोत्रं सद्भैर्मासेन फलं लदेत् संवत्सरेण सिद्धिं च लभते नत्र संशयः अष्टभ्यो ब्राह्मणेभ्यश्च लिखित्वा या समर्पयेत् तस्य विद्या भवेत् सर्वगणेशस्य प्रसादतः। ॐ प्रणम्यं शिरसा देवं गौरीपुत्रं विनायकम् भक्तावासं स्मरे नित्यम् आयुत्कामर्थसिद्धये प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकम् तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकम् लम्बोदरं पञ्चमं च षष्ठं विकटमेव च सप्तमं विघ्नराजेन्द्रं धूम्रवर्णं तथास्तनम् नवमं बालचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तु गजाननम् द्वादशतानि नामानि त्रिशिन्धं यं पतेन्नरः न च विघ्नं भयं तस्य सर्वसिद्धिकरं परम् विद्यार्थी लभते विद्यां धनार्थी लभते धनिम् पुत्रार्थी लभते पुत्रं मोक्षार्थी लभते गतिम् जपेत् गणपतिस्तोत्रं सद्भैर्मासेन फलं लदेत् संवत्सरेण सिद्धिं च लभते नत्र संशयः अष्टभ्यो ब्राह्मणेभ्यश्च लिखित्वा या समर्पयेत् तस्य विद्या भवेत् सर्वगणेशस्य प्रसादतः। ॐ प्रणम्यं शिरसा देवं गौरीपुत्रं विनायकम् भक्तावासं स्मरे नित्यम् आयुत्कामर्थसिद्धये प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकम् तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकम् लम्बोदरं पञ्चमं च षष्ठं विकटमेव च सप्तमं विघ्नराजेन्द्रं धूम्रवर्णं तथास्तनम् नवमं बालचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तु गजाननम् द्वादशतानि नामानि त्रिशिन्धं यं पतेन्नरः न च विघ्नं भयं तस्य सर्वसिद्धिकरं परम् विद्यार्थी लभते विद्यां धनार्थी लभते धनिम् पुत्रार्थी लभते पुत्रं मोक्षार्थी लभते गतिम् जपेत् गणपतिस्तोत्रं सद्भैर्मासेन फलं लदेत् संवत्सरेण सिद्धिं च लभते नत्र संशयः अष्टभ्यो ब्राह्मणेभ्यश्च लिखित्वा या समर्पयेत् तस्य विद्या भवेत् सर्वगणेशस्य प्रसादतः। ॐ प्रणम्यं शिरसा देवं गौरीपुत्रं विनायकम् भक्तावासं स्मरे नित्यम् आयुत्कामर्थसिद्धये प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकम् तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकम् लम्बोदरं पञ्चमं च षष्ठं विकटमेव च
सप्तमं विघ्नराजेन्द्रं धूम्रवर्णं तथास्तनम् नवमं बालचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तु गजाननम् द्वादशतानि नामानि त्रिशिन्धं यं पतेन्नरः न च विघ्नं भयं तस्य सर्वसिद्धिकरं परम् विद्यार्थी लभते विद्यं धनार्थी लभते धनिम् पुत्रार्थी लभते पुत्रं मोक्षार्थी लभते गतिम् जपेत् गणपतिस्तोत्रं सद्भैर्मासेन फलं लभेत् संवत्सरेण सिद्धिं च लभते नत्र संशयः अष्टभ्यो ब्राह्मणेभ्यश्च लिखित्वा या समर्पयेत् तस्य विद्या भवेत् सर्वगणेशस्य प्रसादतः। ॐ प्रणम्यं शिरसा देवं गौरीपुत्रं विनायकम् भक्तावासं स्मरे नित्यम् आयुत्कामर्थसिद्धये प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकम् तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकम् लम्बोदरं पञ्चमं च षष्ठं विकटमेव च सप्तमं विघ्नराजेन्द्रं धूम्रवर्णं तथास्तनम् नवमं बालचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तु गजाननम् द्वादशतानि नामानि त्रिशिन्धं यं पतेन्नरः न च विघ्नं भयं तस्य सर्वसिद्धिकरं परम् विद्यार्थी लभते विद्यं धनार्थी लभते धनिम् पुत्रार्थी लभते पुत्रं मोक्षार्थी लभते गतिम् जपेत् गणपतिस्तोत्रं सद्भैर्मासेन फलं लभेत् संवत्सरेण सिद्धिं च लभते नत्र संशयः अष्टभ्यो ब्राह्मणेभ्यश्च लिखित्वा या समर्पयेत् तस्य विद्या भवेत् सर्वगणेशस्य प्रसादतः। ॐ प्रणम्यं शिरसा देवं गौरीपुत्रं विनायकम् भक्तावासं स्मरे नित्यम् आयुत्कामर्थसिद्धये प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकम् तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकम् लम्बोदरं पञ्चमं च षष्ठं विकटमेव च सप्तमं विघ्नराजेन्द्रं धूम्रवर्णं तथास्तनम् नवमं बालचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तु गजाननम् द्वादशतानि नामानि त्रिशिन्धं यं पतेन्नरः न च विघ्नं भयं तस्य सर्वसिद्धिकरं परम् विद्यार्थी लभते विद्यं धनार्थी लभते धनिम् पुत्रार्थी लभते पुत्रं मोक्षार्थी लभते गतिम् जपेत् गणपतिस्तोत्रं सद्भैर्मासेन फलं लभेत् संवत्सरेण सिद्धिं च लभते नत्र संशयः अष्टभ्यो ब्राह्मणेभ्यश्च लिखित्वा या समर्पयेत् तस्य विद्या भवेत् सर्वगणेशस्य प्रसादतः। ॐ प्रणम्यं शिरसा देवं गौरीपुत्रं विनायकम् भक्तावासं स्मरे नित्यम् आयुत्कामर्थसिद्धये प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकम् तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकम् लम्बोदरं पञ्चमं च षष्ठं विकटमेव च सप्तमं विघ्नराजेन्द्रं धूम्रवर्णं तथास्तनम्
नवमं बालचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तु गजाननम् द्वादशतानि नामानि त्रिसिन्धं यं पठेन्नरः न च विघ्नं भयं तस्य सर्वसिद्धिकरं परम् विद्यार्थी लभते विद्यां धनार्थी लभते धनिम् पुत्रार्थी लभते पुत्रं मोक्षार्थी लभते गतिम् जपेत् गणपतिस्तोत्रं सद्भैर्मासेन फलं लभेत् संवत्सरेण सिद्धिं च लभते नत्र संशयः अष्टभ्यो ब्राह्मणेभ्यश्च लिखित्वा या समर्पयेत् तस्य विद्या भवेत् सर्वगणेशस्य प्रसादतः। ॐ प्रणम्यं शिरसा देवं गौरीपुत्रं विनायकम् भक्तावासं स्मरे नित्यम् आयुत्कामर्थसिद्धये प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकम् तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकम् लम्बोदरं पञ्चमं च षष्ठं विकटमेव च सप्तमं विघ्नराजेन्द्रं धूम्रवर्णं तथास्तनम् नवमं बालचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तु गजाननम् द्वादशतानि नामानि त्रिसिन्धं यं पठेन्नरः न च विघ्नं भयं तस्य सर्वसिद्धिकरं परम् विद्यार्थी लभते विद्यां धनार्थी लभते धनिम् पुत्रार्थी लभते पुत्रं मोक्षार्थी लभते गतिम् जपेत् गणपतिस्तोत्रं सद्भैर्मासेन फलं लभेत् संवत्सरेण सिद्धिं च लभते नत्र संशयः अष्टभ्यो ब्राह्मणेभ्यश्च लिखित्वा या समर्पयेत् तस्य विद्या भवेत् सर्वगणेशस्य प्रसादतः। ॐ प्रणम्यं शिरसा देवं गौरीपुत्रं विनायकम् भक्तावासं स्मरे नित्यम् आयुत्कामर्थसिद्धये प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकम् तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकम् लम्बोदरं पञ्चमं च षष्ठं विकटमेव च सप्तमं विघ्नराजेन्द्रं धूम्रवर्णं तथास्तनम् नवमं बालचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तु गजाननम् द्वादशतानि नामानि त्रिसिन्धं यं पठेन्नरः न च विघ्नं भयं तस्य सर्वसिद्धिकरं परम् विद्यार्थी लभते विद्यां धनार्थी लभते धनिम् पुत्रार्थी लभते पुत्रं मोक्षार्थी लभते गतिम् जपेत् गणपतिस्तोत्रं सद्भैर्मासेन फलं लभेत् संवत्सरेण सिद्धिं च लभते नत्र संशयः अष्टभ्यो ब्राह्मणेभ्यश्च लिखित्वा या समर्पयेत् तस्य विद्या भवेत् सर्वगणेशस्य प्रसादतः। ॐ प्रणम्यं शिरसा देवं गौरीपुत्रं विनायकम् भक्तावासं स्मरे नित्यम् आयुत्कामर्थसिद्धये प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकम् तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकम् लम्बोदरं पञ्चमं च षष्ठं विकटमेव च सप्तमं विघ्नराजेन्द्रं धूम्रवर्णं तथास्तनम् नवमं बालचन्द्रं च दशमं तु विनायकम्
एकादशं गणपतिं द्वादशं तु गजाननम् द्वादशतानि नामानि त्रिसिन्धं यं पतेन्नरः न च विघ्नं भयं तस्य सर्वसिद्धिकरं परम् विद्यार्थी लभते विद्यं धनार्थी लभते धनिम् पुत्रार्थी लभते पुत्रं मोक्षार्थी लभते गतिम् जपेत् गणपतिस्तोत्रं सद्भैर्मासं फलं लदेत् संवत्सरेण सिद्धिं च लभते नत्र संशयः अष्टभ्यो ब्राह्मणेभ्यश्च लिखित्वा या समर्पयेत् तस्य विद्या भवेत् सर्वगणेशस्य प्रसादतः। ॐ प्रणम्यं शिरसा देवं गौरीपुत्रं विनायकम् भक्तावासं स्मरे नित्यम् आयुत्कामर्थसिद्धये प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकम् तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकम् लम्बोदरं पञ्चमं च षष्ठं विकटमेव च सप्तमं विघ्नराजेन्द्रं धूम्रवर्णं तथास्तनम् नवमं बालचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तु गजाननम् द्वादशतानि नामानि त्रिसिन्धं यं पतेन्नरः न च विघ्नं भयं तस्य सर्वसिद्धिकरं परम् विद्यार्थी लभते विद्यं धनार्थी लभते धनिम् पुत्रार्थी लभते पुत्रं मोक्षार्थी लभते गतिम् जपेत् गणपतिस्तोत्रं सद्भैर्मासं फलं लदेत् संवत्सरेण सिद्धिं च लभते नत्र संशयः अष्टभ्यो ब्राह्मणेभ्यश्च लिखित्वा या समर्पयेत् तस्य विद्या भवेत् सर्वगणेशस्य प्रसादतः। ॐ प्रणम्यं शिरसा देवं गौरीपुत्रं विनायकम् भक्तावासं स्मरे नित्यम् आयुत्कामर्थसिद्धये प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकम् तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकम् लम्बोदरं पञ्चमं च षष्ठं विकटमेव च सप्तमं विघ्नराजेन्द्रं धूम्रवर्णं तथास्तनम् नवमं बालचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तु गजाननम् द्वादशतानि नामानि त्रिसिन्धं यं पतेन्नरः न च विघ्नं भयं तस्य सर्वसिद्धिकरं परम् विद्यार्थी लभते विद्यं धनार्थी लभते धनिम् पुत्रार्थी लभते पुत्रं मोक्षार्थी लभते गतिम् जपेत् गणपतिस्तोत्रं सद्भैर्मासं फलं लदेत् संवत्सरेण सिद्धिं च लभते नत्र संशयः अष्टभ्यो ब्राह्मणेभ्यश्च लिखित्वा या समर्पयेत् तस्य विद्या भवेत् सर्वगणेशस्य प्रसादतः। ॐ प्रणम्यं शिरसा देवं गौरीपुत्रं विनायकम् भक्तावासं स्मरे नित्यम् आयुत्कामर्थसिद्धये प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकम् तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकम् लम्बोदरं पञ्चमं च षष्ठं विकटमेव च सप्तमं विघ्नराजेन्द्रं धूम्रवर्णं तथास्तनम् नवमं बालचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तु गजाननम्
द्वादशतानि नामानि त्रिशिन्धं यं पतेन्नरः न च विघ्नं भयं तस्य सर्वसिद्धिकरं परम् विद्यार्थी लभते विद्यं धनार्थी लभते धनिं पुत्रार्थी लभते पुत्रं मोक्षार्थी लभते गतिम् जपेत् गणपतिस्तोत्रं सद्भैर्मासं फलं लदेत् संवत्सरेण सिद्धिं च लभते नत्र संशयः अष्टभ्यो ब्राह्मणेभ्यश्च लिखित्वा या समर्पयेत् तस्य विद्या भवेत् सर्वगणेशस्य प्रसादतः। ॐ प्रणम्यं शिरसा देवं गौरीपुत्रं विनायकम् भक्तावासं स्मरे नित्यम् आयुत्कामर्थसिद्धये प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठं विकटमेव च सप्तमं विघ्नराजेन्द्रं धूम्रवर्णं तथास्तनम् नवमं बालचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तु गजाननं द्वादशतानि नामानि त्रिशिन्धं यं पतेन्नरः न च विघ्नं भयं तस्य सर्वसिद्धिकरं परम् विद्यार्थी लभते विद्यं धनार्थी लभते धनिं पुत्रार्थी लभते पुत्रं मोक्षार्थी लभते गतिम् जपेत् गणपतिस्तोत्रं सद्भैर्मासं फलं लदेत् संवत्सरेण सिद्धिं च लभते नत्र संशयः अष्टभ्यो ब्राह्मणेभ्यश्च लिखित्वा या समर्पयेत् तस्य विद्या भवेत् सर्वगणेशस्य प्रसादतः। ॐ प्रणम्यं शिरसा देवं गौरीपुत्रं विनायकम् भक्तावासं स्मरे नित्यम् आयुत्कामर्थसिद्धये प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठं विकटमेव च सप्तमं विघ्नराजेन्द्रं धूम्रवर्णं तथास्तनं नवमं बालचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तु गजाननं द्वादशतानि नामानि त्रिशिन्धं यं पतेन्नरः न च विघ्नं भयं तस्य सर्वसिद्धिकरं परम् विद्यार्थी लभते विद्यं धनार्थी लभते धनिं पुत्रार्थी लभते पुत्रं मोक्षार्थी लभते गतिम् जपेत् गणपतिस्तोत्रं सद्भैर्मासं फलं लदेत् संवत्सरेण सिद्धिं च लभते नत्र संशयः अष्टभ्यो ब्राह्मणेभ्यश्च लिखित्वा या समर्पयेत् तस्य विद्या भवेत् सर्वगणेशस्य प्रसादतः। ॐ प्रणम्यं शिरसा देवं गौरीपुत्रं विनायकम् भक्तावासं स्मरे नित्यम् आयुत्कामर्थसिद्धये प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठं विकटमेव च सप्तमं विघ्नराजेन्द्रं धूम्रवर्णं तथास्तनं नवमं बालचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तु गजाननं द्वादशतानि नामानि त्रिशिन्धं यं पतेन्नरः
न च विघ्नं भयं तस्य सर्वसिद्धिकरं परम्। विद्यार्थी लभते विद्यं धनार्थी लभते धनिम्। पुत्रार्थी लभते पुत्रं मोक्षार्थी लभते गतिम्। जपेत् गणपतिस्तोत्रं सद्भैर्मासं फलं लभेत्। संवत्सरेण सिद्धिं च लभते नत्र संशयः। अष्टभ्यो ब्राह्मणेभ्यश्च लिखित्वा या समर्पयेत् तस्य विद्या भवेत् सर्वगणेशस्य प्रसादतः। प्रणम्यं शिरसा देवं गौरीपुत्रं विनायकम्। भक्तावासं स्मरे नित्यम् आयुत्कामर्थसिद्धये। प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकम्। तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकम्। लम्बोदरं पञ्चमं च षष्ठं विकटमेव च। सप्तमं विघ्नराजेन्द्रं धूम्रवर्णं तथास्तनम्। नवमं बालचन्द्रं च दशमं तु विनायकम्। एकादशं गणपतिं द्वादशं तु गजाननं। द्वादशतानि नामानि त्रिशिन्धं यं पतेन्नरः। न च विघ्नं भयं तस्य सर्वसिद्धिकरं परम्। विद्यार्थी लभते विद्यं धनार्थी लभते धनिम्। पुत्रार्थी लभते पुत्रं मोक्षार्थी लभते गतिम्। जपेत् गणपतिस्तोत्रं सद्भैर्मासं फलं लभेत्। संवत्सरेण सिद्धिं च लभते नत्र संशयः। अष्टभ्यो ब्राह्मणेभ्यश्च लिखित्वा या समर्पयेत् तस्य विद्या भवेत् सर्वगणेशस्य प्रसादतः। प्रणम्यं शिरसा देवं गौरीपुत्रं विनायकम्। भक्तावासं स्मरे नित्यम् आयुत्कामर्थसिद्धये। प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकम्। तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकम्। लम्बोदरं पञ्चमं च षष्ठं विकटमेव च। सप्तमं विघ्नराजेन्द्रं धूम्रवर्णं तथास्तनम्। नवमं बालचन्द्रं च दशमं तु विनायकम्। एकादशं गणपतिं द्वादशं तु गजाननं। द्वादशतानि नामानि त्रिशिन्धं यं पतेन्नरः। न च विघ्नं भयं तस्य सर्वसिद्धिकरं परम्। विद्यार्थी लभते विद्यं धनार्थी लभते धनिम्। पुत्रार्थी लभते पुत्रं मोक्षार्थी लभते गतिम्। जपेत् गणपतिस्तोत्रं सद्भैर्मासं फलं लभेत्। संवत्सरेण सिद्धिं च लभते नत्र संशयः। अष्टभ्यो ब्राह्मणेभ्यश्च लिखित्वा या समर्पयेत् तस्य विद्या भवेत् सर्वगणेशस्य प्रसादतः। प्रणम्यं शिरसा देवं गौरीपुत्रं विनायकम्। भक्तावासं स्मरे नित्यम् आयुत्कामर्थसिद्धये। प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकम्। तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकम्। लम्बोदरं पञ्चमं च षष्ठं विकटमेव च। सप्तमं विघ्नराजेन्द्रं धूम्रवर्णं तथास्तनम्। नवमं बालचन्द्रं च दशमं तु विनायकम्। एकादशं गणपतिं द्वादशं तु गजाननं। द्वादशतानि नामानि त्रिशिन्धं यं पतेन्नरः। न च विघ्नं भयं तस्य सर्वसिद्धिकरं परम्।
विद्यार्थी लभते विद्यां धनार्थी लभते धनिं पुत्रार्थी लभते पुत्रं मोक्षार्थी लभते गतिम् जपेत् गणपतिस्तोत्रं सद्भैर्मासं फलं लदेत् संवत्सरेण सिद्धिं च लभते नत्र संशयः अष्टभ्यो ब्राह्मणेभ्यश्च लिखित्वा या समर्पयेत् तस्य विद्या भवेत् सर्वगणेशस्य प्रसादतः। ॐ प्रणम्यं शिरसा देवं गौरीपुत्रं विनायकम् भक्तावासं स्मरे नित्यम् आयुत्कामर्थसिद्धये प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठं विकटमेव च सप्तमं विघ्नराजेन्द्रं धूम्रवर्णं तथास्तनं नवमं बालचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तु गजाननं द्वादशतानि नामानि त्रिशिन्धं यं पतेन्नरः न च विघ्नं भयं तस्य सर्वसिद्धिकरं परं विद्यार्थी लभते विद्यां धनार्थी लभते धनिं पुत्रार्थी लभते पुत्रं मोक्षार्थी लभते गतिम् जपेत् गणपतिस्तोत्रं सद्भैर्मासं फलं लदेत् संवत्सरेण सिद्धिं च लभते नत्र संशयः अष्टभ्यो ब्राह्मणेभ्यश्च लिखित्वा या समर्पयेत् तस्य विद्या भवेत् सर्वगणेशस्य प्रसादतः। ॐ प्रणम्यं शिरसा देवं गौरीपुत्रं विनायकम् भक्तावासं स्मरे नित्यम् आयुत्कामर्थसिद्धये प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठं विकटमेव च सप्तमं विघ्नराजेन्द्रं धूम्रवर्णं तथास्तनं नवमं बालचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तु गजाननं द्वादशतानि नामानि त्रिशिन्धं यं पतेन्नरः न च विघ्नं भयं तस्य सर्वसिद्धिकरं परं विद्यार्थी लभते विद्यां धनार्थी लभते धनिं पुत्रार्थी लभते पुत्रं मोक्षार्थी लभते गतिम् जपेत् गणपतिस्तोत्रं सद्भैर्मासं फलं लदेत् संवत्सरेण सिद्धिं च लभते नत्र संशयः अष्टभ्यो ब्राह्मणेभ्यश्च लिखित्वा या समर्पयेत् तस्य विद्या भवेत् सर्वगणेशस्य प्रसादतः। ॐ प्रणम्यं शिरसा देवं गौरीपुत्रं विनायकम् भक्तावासं स्मरे नित्यम् आयुत्कामर्थसिद्धये प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठं विकटमेव च सप्तमं विघ्नराजेन्द्रं धूम्रवर्णं तथास्तनं नवमं बालचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तु गजाननं द्वादशतानि नामानि त्रिशिन्धं यं पतेन्नरः न च विघ्नं भयं तस्य सर्वसिद्धिकरं परं विद्यार्थी लभते विद्यां धनार्थी लभते धनिं
पुत्रार्थी लभते पुत्रं मोक्षार्थी लभते गतिम् जपेत् गणपतिस्तोत्रं सद्भैर्मासं फलं लदेत् संवत्सरेण सिद्धिं च लभते नत्र संशयः अष्टभ्यो ब्राह्मणेभ्यश्च लिखित्वा या समर्पयेत् तस्य विद्या भवेत् सर्वगणेशस्य प्रसादतः। ॐ प्रणम्यं शिरसा देवं गौरीपुत्रं विनायकम् भक्तावासं स्मरे नित्यम् आयुत्कामर्थसिद्धये प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठं विकटमेव च सप्तमं विघ्नराजेन्द्रं धूम्रवर्णं तथास्तनं नवमं बालचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तु गजाननं द्वादशतानि नामानि त्रिशिन्धं यं पतेन्नरः न च विघ्नं भयं तस्य सर्वसिद्धिकरं परं विद्यार्थी लभते विद्यां धनार्थी लभते धनिं पुत्रार्थी लभते पुत्रं मोक्षार्थी लभते गतिम् जपेत् गणपतिस्तोत्रं सद्भैर्मासं फलं लदेत् संवत्सरेण सिद्धिं च लभते नत्र संशयः अष्टभ्यो ब्राह्मणेभ्यश्च लिखित्वा या समर्पयेत् तस्य विद्या भवेत् सर्वगणेशस्य प्रसादतः। ॐ प्रणम्यं शिरसा देवं गौरीपुत्रं विनायकम् भक्तावासं स्मरे नित्यम् आयुत्कामर्थसिद्धये प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठं विकटमेव च सप्तमं विघ्नराजेन्द्रं धूम्रवर्णं तथास्तनं नवमं बालचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तु गजाननं द्वादशतानि नामानि त्रिशिन्धं यं पतेन्नरः न च विघ्नं भयं तस्य सर्वसिद्धिकरं परं विद्यार्थी लभते विद्यां धनार्थी लभते धनिं पुत्रार्थी लभते पुत्रं मोक्षार्थी लभते गतिम् जपेत् गणपतिस्तोत्रं सद्भैर्मासं फलं लदेत् संवत्सरेण सिद्धिं च लभते नत्र संशयः अष्टभ्यो ब्राह्मणेभ्यश्च लिखित्वा या समर्पयेत् तस्य विद्या भवेत् सर्वगणेशस्य प्रसादतः। ॐ प्रणम्यं शिरसा देवं गौरीपुत्रं विनायकम् भक्तावासं स्मरे नित्यम् आयुत्कामर्थसिद्धये प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठं विकटमेव च सप्तमं विघ्नराजेन्द्रं धूम्रवर्णं तथास्तनं नवमं बालचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तु गजाननं द्वादशतानि नामानि त्रिशिन्धं यं पतेन्नरः न च विघ्नं भयं तस्य सर्वसिद्धिकरं परं विद्यार्थी लभते विद्यां धनार्थी लभते धनिं पुत्रार्थी लभते पुत्रं मोक्षार्थी लभते गतिम्
जपेत् गणपतिस्तोत्रं सद्भिर्मासन् फलं लदेत् संवत्सरेण सिद्धिं च लभते नत्र संशयः अष्टभ्यो ब्राह्मणेभ्यश्च लिखित्वा या समर्पयेत् तस्य विद्या भवेत् सर्वगणेशस्य प्रसादतः। ॐ प्रणम्यं शिरसा देवं गौरीपुत्रं विनायकम् भक्तावासं स्मरे नित्यम् आयुत्कामर्थसिद्धये प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठं विकटमेव च सप्तमं विघ्नराजेन्द्रं धूम्रवर्णं तथास्तनं नवमं बालचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तु गजाननं द्वादशतानि नामानि त्रिशिन्धं पतेन्नरः न च विघ्नं भयं तस्य सर्वसिद्धिकरं परं विद्यार्थी लभते विद्यां धनार्थी लभते धनिं पुत्रार्थी लभते पुत्रं मोक्षार्थी लभते गतिम् जपेत् गणपतिस्तोत्रं सद्भिर्मासन् फलं लदेत् संवत्सरेण सिद्धिं च लभते नत्र संशयः अष्टभ्यो ब्राह्मणेभ्यश्च लिखित्वा या समर्पयेत् तस्य विद्या भवेत् सर्वगणेशस्य प्रसादतः।